नमस्सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। सुधा श्रीकांत। अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि अ इ उण ऋल ऋक् एयोम् अयौच् ल नोल् ऋ ल ऋ लक् अ इ उण ऋल लक् एयोम् अयौच् हयवरट् लण् न्यमगणनम् झभञ् घढधश् जबगडदश् खप छठथ चटतौ कपै शशसर् हल् इति माहेश्वराणि सूत्राणि। स्थानयत्न विवेकः अकुह विसर्जनीयानां कण्ठः इचुयशानां तालु ऋटुरषाणां मूर्धा लुतुलसानां दन्ताः उपूपद्मानीयानामोष्ठौ न्यमगणनानां नासिका च। एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठम् वकारस्य दन्तोष्ठम् जिह्वामूलीयस्य जिह्वामूलम् नासिकानुस्वारस्य यत्नो द्विधा आभ्यन्तरो बाह्यश्च। आभ्यन्तरप्रयत्नः पञ्चधा स्पृष्टेशत् स्पृष्टेशद्विवृत विवृतसंवृतभेदात् तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् ईषत् स्पृष्टम् अन्तःस्थानाम् ईषद्विवृतमूष्मणाम् विवृतं स्वराणाम् ह्रस्वस्यावर्णस्य प्रयोगे संवृतम् प्रक्रियादशायां तु विवृतमेव बाह्यप्रयत्नस्तु एकादशधा विवारः संवारः श्वासो नादो घोषो घोषोऽल्पप्राणो महाप्राण उदात्तः अनुदात् उदात्तोनुदात्तस्वरितश्चेति। खरो विवाराः श्वासाघोषाश्च हषसंवारानादाघोषाश्च वर्गाणां प्रथमतृतीयपञ्चमयणश्चाल्पप्राणाः वर्गाणां द्वितीयचतुर्थौ शलश्च महाप्राणाः कादयो मावसाना स्पर्शाः यणोऽन्तस्थाः शल ऊष्माणः अचः स्वराः ख ख इति ककाभ्यां प्रागर्घविसर्दसदृशो जिह्वामूलीयः। प ख इति पफाभ्यां प्रागर्घविसर्जसदृश उपद्मानीयः। अम् अह इत्यच्छः पुरौ अनुस्वारविसर्गौ स्वरसन्धिप्रकरणम् इको यणचि एचो यवायावः वान्तो हि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवेये चच्छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतकोरसिद्धः आद्गुणः वृद्धेचि एत्येधत्युत्सु आटश्च उपसर्गादृतिधातौ वासुप्यापिशलेः औतोंशसोः एङि पररूपम् ओमाङोश्च तस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकः सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्यसि च वा छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति नसिंहसोश्च ऋत उत् ख्यत्यात्परस्य अतोरोप्लुतादप्लुते हसि च। धन्यवादाः, बहु सम्यक् भगिनी, सम्यक् उच्चरितम्। धन्यवादः। विजयलक्ष्मी भगिनी।
नमस्ते भगिनी, श्रूयते वा? हा श्रूयते। वृद्धिरादैच् अदें गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके निति च दीधीवे वीटां हलोनन्तरा संयोगः मुखनासिका वचनोनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यं अद सोमात् शे निपात एका जनां ओत् संबुद्धौ शाकल्यस्येतावनार्षे उयः ऊ ईदूतौ च सप्तम्यर्थे दाधा घोदाप् आद्यन्तवदेकस्मिन् स्तोश्चुनाश्चुः ष्टुनाष्टुः न पदान्ताट्टोरणां तोषी शात् यरोनुनासिकेनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां झलाञ्झषि अभ्यासे चर्च खरि च वावसाने अणोप्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वापदान्तस्य तोर्लि उदस्थास्तम्भो पूर्वस्य झयोः अन्यतरस्यां षश्चोटि हलोयमान्यमि लोपः झरो झरि सवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयमगार्ग्यकाश्यपगालवानाम् मतुवसोरुसम्बुद्धौ छन्दसि अत्रानुनासिकपूर्वस्य तु वा आतोटि नित्यम् अनुनासिकात् परोऽनुस्वारः समस्तुटि पुमक्खय्यं परे नश्चव्यप्रशान् उभयथर्क्षु दीर्घादटि समानपादे नृन्पे स्वतवान् पायौ कानाम्रेडिते ढोढे लोपः रोरि खरवसानयोर्विसर्जनीयः रोसुपि भो भगो अघो अपूर्वस्य योषि व्योर्लघुप्रयत्नतरशाकटायनस्य लोपशाकल्यस्य ओतो गार्ग्यस्य उञ् च पदे हलि सर्वेषां मोनुस्वारः नश्चापदान्तस्य झलि मोराजि समः क्वौ हेम परे वा न परे नः नो कुक्टुक्षरि डसि धुट् नश्च शीतुक् ङमो ह्रस्वादचि नमुन्नित्यं मय उयो वो वा विसर्जनीयस्य सः शर्परे विसर्जनीयः वा शरि कुप्वोः कः पौ च सोपदादौ इणशः नमस्पुरसोर्गत्योः इदुदुपधस्य च प्रत्ययस्य समाप्त। सम्यक्, उत्तमं भगिनि, सम्यक् उक्तं, धन्यवादाः। लघुसिद्धान्तकौमुद्याः विसर्गसन्धिप्रकरणम् अस्माभिः अधीयमानमस्ति। अस्य अध्यायस्य प्रथमभागे अस्माभिः विसर्गसन्धिः, तत्र कानि कानि कार्याणि भवन्ति, कथम् आरम्भः कर्तव्यः इति ज्ञातम्। ततः गतवर्गे विसर्गस्य सकारादेशः, रुत्वं विसर्गः विसर्गस्य सकारादेशः, आदौ अस्माकं चित्रं पश्यामः चेत् तत्र एतावदिदानीम् अस्माभिः ज्ञातमस्ति। सकारः वयं दृष्टवन्तः, प्रायेण सन्धिकार्यस्य आरम्भः सकारात् भवति, यत्र सुबन्तेषु तिङन्तेषु बहुषु प्रत्ययेषु अन्ते सकारः भवति, तस्मात् सकारात् प्रायेण आरम्भः भवति। तस्य सकारस्य ससजुषोरुः इति सूत्रेण पदान्तस्य सस्य रुः स्यात् इत्यनेन रुत्वं भवति। पदान्ते यः सकारः तस्य स्थाने जष्त्वं बाधित्वा रुत्वं भवति।
रू इत्युक्ते वस्तुतः रेफः एव श्रूयते, तत्र अनुनासिकः उकारः भेदज्ञापनार्थः एव अस्ति. सो द रीजन् टु इन्क्लूड् दट् उकार इस् टु डिस्टिङ्ग्विश् इट् फ्रम् द रेफ. एतदपि ज्ञातवन्तः केषुचित् पदेषु, यथा अन्तर् प्रातर् पुनर् इत्यादि केषुचित् अव्ययेषु, एवमेव ऋकारान्तशब्दानां सम्बोधने पञ्चमीषष्ठीविभक्तौ च रेफान्तः एव शब्दः भवति, तत्र रुभिन्नः रेफः भवति. यदि रुः तर्हि रोः निष्पत्तिः तु ससजुषोरुः इत्यस्मात् भवति. अत्र केनचित् छात्रेण एकः प्रश्नः पृष्टः, तदपि तस्य उत्तरम् अन्येषामपि सः प्रश्नः भवेत्. तेन पृष्टं, गत अध्याये यदा अस्माभिः नश्चव्यप्रशान् कानां रेडिते इत्यादिभिः सूत्रैः रुत्वं कृतं, तत्र अनुनासिकः अनुस्वारः कृतः. रोः पूर्वस्य अनुनासिकादेशः, पूर्वस्मात् परः अनुस्वारागमः इति. अत्र किमर्थं न क्रियते इति पृष्टम्. उत्तरं ज्ञातं स्यात्, तत्र ससजुषोरुः इति अष्टमाध्यायस्य द्वितीयपादे एव ऋत्वमस्ति. अग्रे तृतीयपादे मतुवसो रुसम्बुद्धौ छन्दसि इति आरभ्य द्वादशसूत्राणि यावत् भिन्नः अधिकारः अस्ति, रु इत्ययम् अधिकारः. अत्र अनुनासिकः पूर्वस्य इत्येव सूत्रेण उक्तम्. अत्र इत्यस्य कोऽर्थः, तस्मिन् प्रकरणे, मतुवसोरुसम्बुद्धौ छन्दसि इत्यस्मिन् प्रकरणे विद्यमानैः सूत्रैः यदा ऋत्वं विधीयते अथवा कदाचित् अन्यत् कार्यं विधीयते, तत्रैव अनुनासिकः अनुस्वारः भवति. ससजुषोरुः इति तस्मिन् प्रकरणे नास्ति, अतः अत्र ऋत्वानन्तरम् अनुनासिकस्य अनुस्वारस्य प्रसक्तिः नास्ति. एवं च ऋत्वे कृते अथवा रुभिन्नः रेफः स्वयमस्ति चेदपि उभयोः रेफयोः समानं सूत्रमस्ति, खरवसानयोर्विसर्जनीयः इति. खरवसानयोर्विसर्जनीयः इति सूत्रदृष्ट्या रुः वा भवतु, रुभिन्नः रेफः वा भवतु, भेदः नास्ति. सो दिस् सूत्र डज़ नॉट डिफरेंशिएट बिटवीन वॉट काइंड ऑफ रेफ. इट इज ओनली वेन वी कम हियर, यदा उत्वस्य विषये चिन्तयामः, यकारस्य विषये चिन्तयामः, तत्रैव रुः वा रुभिन्नः रेफः वा इति चिन्तनीयं भवति. विसर्गः खरवसानयोर्विसर्जनीयः इति विसर्गादेशं कर्तुं चिन्तनीयं नास्ति. पदान्ते विद्यमानस्य रेफस्य अवसाने खरिपरे विसर्गादेशः भवति. सो फ्रम् हियर् आल् दिस् इस् अ कामन् पाथ्वे इर्रेस्पेक्टिव् आफ् हौ यु आर् डिरैविङ्ग् द रेफ. एवञ्च अनेन सूत्रेण विसर्गादेशः विधीयते. यदि संहिता नास्ति तर्हि अवसाने विसर्गः भवति. संहिता अस्ति चेत् खर् वर्णे परे विसर्गः भवति. विसर्गे कृते पुनः विसर्गस्य आदेशः क्रियते विसर्जनीयस्य सह इति सूत्रेण. विसर्गस्य खरि परे सकारादेशः इति सामान्येन सकारादेशः विधीयते, किन्तु अस्य सकारादेशस्य अपवादाः सन्ति. अत्र अन्यानि त्रीणि कार्याणि यानि दर्शितानि, उपध्मानीयजिह्वामूलीयविसर्गाः अथवा केवलविसर्गः अथवा सत्त्वषत्वे इति, सर्वमपि सकारादेशस्य अपवादभूतं भवति. अतः यदि अपवादस्य अवकाशः अस्ति तर्हि अपवादसूत्रस्य प्रवृत्तिः भवति, नो चेत् विसर्जनीयस्य सह इत्यनेन सकारादेशः भवति इति क्रमः. इदं सर्वदा स्मर्तव्यम्. व्याकरणम् इत्युक्ते उत्सर्गः अपवादः. उत्सर्गापवाद
ईज द बेड्रॉक ऑफ पाणिनीयन व्याकरण अत्र अन्यत् किमपि नास्ति कः उत्सर्गः कः अपवादः पठनवेलायाम् अथवा अध्ययनवेलायाम् आदौ उत्सर्गसूत्रस्य अध्ययनं कुर्मः ततः अपवादानां विषये वयं जानीमः यतोहि उत्सर्गम् अज्ञात्वा अपवादस्य ज्ञानं क्लेशाय अतः ज्ञातुम् आदौ उत्सर्गः ततः अपवादाः इति भवन्ति किन्तु यदा सूत्रं प्रवर्तते तदा आदौ अपवादः अनन्तरमेव उत्सर्गः So while actually applying the sutras, we should always think of the apavada first. Only when we have confirmed that none of the apavadas apply, then you can apply the utsarga. So you cannot first randomly, the moment you see khar, you cannot apply visarjaniyasya saha. Even if the sutra says khari pare visarjaniyasya saha bhavati, sarvatra asya sutrasya pravrittihi naiva bhavati. कुत्र कुत्र अपवादाः सन्ति तेषाम् अपवादानां प्रवृत्तिः भवति वा इति ज्ञात्वा कस्यापि अपवादस्य अवकाशः नास्ति चेत् उत्सर्गसूत्रस्य प्रवृत्तिः भवति अतः अद्यतनवर्गे वयं सकारादेशस्य ये अपवादाः सन्ति तेषां विषये जानीमः एतावत्तु ज्ञातम् इति भावयामि ससजुषोरुः इति ऋत्वविधायकं सूत्रं खरवसानयोर्विसर्जनीयः इति विसर्ग आदेशविधायकं सूत्रं विसर्जनीयस्य सः इति विसर्गस्य सकारादेशविधायकं सूत्रम् इदानीम् अग्रे गच्छामः अत्र वस्तुतः विसर्जनीयस्य सः इत्यस्य समानान्तरं त्रीणि सूत्राणि सन्ति शर्परे विसर्जनीयः वा शरी कुप्वोः कः पौच इति त्रीणि अपि सूत्राणि अस्य अपवादभूतानि तत्र शर्परे विसर्जनीयः इति सूत्रं लघुसिद्धान्तकौमुद्यां नास्ति इट् इस् नाट् इन्क्लूडेड् इन् द लघुकौमुदी तथापि अस्य प्रयोगः भवति ज्ञानार्थं टु मेक् श्योर् वि आर् लर्निङ्ग् इट् काम्प्रहेन्सिव्लि मया इदं सूत्रम् अपि अत्र पाठ्यते अत एव अत्र लघुसिद्धान्तकौमुदी सङ्ख्या नास्ति इदम् अत्र विसर्गसन्धिप्रकरणे नास्ति शर्परे विसर्जनीयः इति सूत्रम् शर्परे विसर्जनीयः इति पदद्वयं पूर्वतनसूत्रात् विसर्जनीयस्य इति अनुवर्तते खरवसानयोः इत्यतः खरी इत्यपि अनुवर्तते किं ज्ञायते अत्र विसर्जनीयस्य विसर्जनीयः इति सूत्रं विसर्गस्य स्थाने विसर्गः भवति किमर्थं वक्तव्यम् इति चेत् इदं सूत्रं नास्ति चेत् सामान्यतः विसर्गस्य स्थाने सकारादेशः भवति सकारादेशं बाधितुं विसर्गस्य स्थाने विसर्गः एव आदेशत्वेन विधीयते सो हि इस् गिविङ्ग् अ आदेश आफ् visarga on visarga just like we saw in moraji samakau ityadishu makarasya sthane makarah bhavati kimartham tatra apavadaah santi che tasya badhanartham ityachyate evameva atra sakaradeshasya badhanartham visargasya sthane visargah bhavati kada bhavati sharpare khari iti निमित्तं दीयते शर्परे खरि विसर्जनीयस्य विसर्जनीयः न तु अन्यत् अन्यत् किमपि न भवति विसर्गस्य विसर्गः एव भवति विसर्गत्वेनैव तस्य उच्चारणं करणीयम् इति सूत्रस्य तात्पर्यं विसर्जनीयस्य सः इत्यस्य सकारादेशस्य अयम् अपवादः कुत्र भवति तर्हि इति चेत् विसर्गः विसर्गानन्तरं शर्परे खरि इत्युक्ते खर्वर्णः खर्वर्णात् अनन्तरं शर्वर्णः सो दिस् इस् द काम्बिनेशन् वि नीड् अ खर् फालोड् बै अ शर् शर् इति तु अत्यन्तं सरलं श ष स इति त्रयः एव वर्णाः
खर्वर्णः खर्वर्णाद् अनन्तरं शर्वर्णः अस्ति चेत् विसर्गस्य स्थाने विसर्ग एव भवति इति सूत्रार्थः अत्यन्तं प्रसिद्धिः अस्य सूत्रस्य क्षकारे परे भवति अत्र वस्तुतः देर आर वेरी लिमिटेड कॉम्बिनेशंस ऑफ खर प्लस शर विच एक्चुअली अकर इन द लैंग्वेज भाषायां खर्वर्णाद् अनन्तरं तदपि पदस्य आदौ विसर्गः पदान्ते अस्ति अग्रिम पदस्य आदौ खर्वर्णः शर्वर्णः इति चेत् वस्तुतः द्वित्राः एव भवन्ति देर आर ओनली as far as I know only three combinations which occur there may be one or two more but as far as I know I can recollect only three kakarah murdhanya shakarah yatra yatra ksha iti asti ayam tu atyantam prachurataya bhavati अतो हि सर्वत्र क्षकारात् आरभ्यमाणानि पदानि बहूनि सन्ति अतः यत्र यत्र क्षकारः तस्मात् पूर्वं विसर्गः तत्र अस्य सूत्रस्य प्रवृत्तिः भवति एतदतिरिच्य तकारः सकारः इति कदाचित् भवति इदं तु अत्यन्तं विरलमेव एवमेव पकारः सकारः इति कश्चित् वर्णसमुदायः अस्ति एतेषु एव आदौ खर्वर्णः ततः परं तत्र शर्वर्णः अस्ति चेत् विसर्गस्य स्थाने विसर्गः भवति इति सूत्रस्य अर्थः चन्द्रः क्षीणः इत्यस्ति चन्द्रः इत्यत्र विसर्गः वस्तुतः अत्र पूर्वं विसर्गः न भवेत् सो चन्द्र अत्र विसर्ग चन्द्र अत्र विसर्गः अस्ति विसर्गः कथम् उत्पन्नः चन्द्रस् तत्र ससजुषोरुः खरवसानयोर्विसर्जनीयः खरिपरे विसर्गः उत्पन्नः अग्रे क्षीणः इत्यस्ति ककारः शकारः शर्परे खरि अर्थात् खर्वर्णः यथा पुमः खय्यं परे इत्यत्रापि दृष्टं खैवर्णः अग्रे अम् वर्णः एवमत्र खर् तस्मादनन्तरं शर्वर्णः अस्ति चेत् विसर्गस्य विसर्गः चन्द्रः क्षीणः इत्येव उच्चारणं भवेत् चन्द्रः क्षीणः इति जिह्वामूलीयः न भवति सो वी विल् नाट् गेट् जिह्वामूलीय नाट् गेट् सकार केवलम् अत एव सूत्रार्थे किमुक्तं विसर्गस्य विसर्ग एव न तु अन्यत् सकारोऽपि न भवति सकारस्य अपवादत्वेन कुप्वोः कः पौ च इति दृष्टं तदपि न भवति सो द विसर्ग विल् रिमेन् एस् अ विसर्ग एण्ड् यू केन् नाट् रीप्लेस् इट् वित् ईदर् सकार आर् जिह्वामूलीय सो चन्द्रः क्षीणः इति विसर्गस्य विसर्गत्वेनैव उच्चारणं करणीयं विशिष्य श्लोकेषु श्लोकानाम् उच्चारणे यत्र यत्र क्षकारः भवति तत्र सर्वत्र क्षमः क्षामः समीहनः समदुःखसुखः क्षमी इत्यादिषु सर्वत्रापि विसर्गस्य उच्चारणं तथैव करणीयं तत्र किं कारणम् इति चेत् इदं सूत्रम् शर्परे विसर्जनीयः शर्परे खरि विसर्गस्य विसर्ग एव भवति अन्यत् किमपि न भवति इति अनेन सूत्रेण उच्यते अत्र तान्येव उदाहरणानि दत्तानि सन्ति क्षमः क्षामः समदुःखसुखः क्षमी कः सरुः सरु सरु शब्दस्य खड्गमुष्टिः इत्यर्थः स्क्याबर्ड् इत्युच्यते आङ्ग्लभाषायां खड्गकोशः खड्गं स्थापयितुं यः कोशः भवति तस्य सरुः इति नाम भवति तस्मिन् परे अपि कः सरुः तत्र कः सरुः इति सकारादेशः
न भवति इति तात्पर्यम्। एवमेव पकार सकारयोः प्सा इति कश्चित् धातुः अस्ति, तत्र प्सातम् अद्भिः प्सातम् इत्यत्रापि जिह्वामूली उपध्मानीयो वा सकारो वा न भवति, विसर्गस्य विसर्ग एव भवति इति शर्परे विसर्जनीयः इत्यस्य उदाहरणानि। सो वी सी दट् इन् फ्यू काम्बिनेशन्स् बट् द मोस्ट् पाप्युलर् एण्ड् द मोस्ट् यूस्फुल् फार् प्रनन्सियेशन् इस् दिस् क्ष, बिकास् क्ष इस् आल्वेस् शर्परे खै खरि। So whenever there is visarga before ksha, we cannot pronounce it as jihvamuliya. Instead, we have to pronounce it as the full visarga. Ardha visarga sadrishah jihvamuliya na bhavati, visarga eva bhavati. Ayam prathamaha apavadaha, tatra visargasya visarga eva bhavati iti. Agrimam sutramasti va shari. तेनैव क्रमेण अस्माभिः गन्तव्यं विसर्जनीयस्य सह शर्परे विसर्जनीयः वा शरि इति सूत्रं। विसर्जनीयस्य विसर्जनीयः विकल्पेन भवति। सो विसर्गस्य विसर्गः वा कदा? शरिपरे। अत्र तु केवलं शर् इत्येव निमित्तं भवति। श श स एतेषु त्रिषु वर्णेषु साक्षात् परेषु। पूर्वतनसूत्रे किमुक्तं? शर्परे खरि, खर् प्लस् शर् इति पूर्वमासीत्। अत्र तु साक्षात् शर्वर्णः एव निमित्तत्वेन स्वीक्रियते। शरि विसर्गस्य विसर्गः वा स्यात्। तत्र शरी इत्यत्र श श स इति त्रयः वर्णाः, विसर्गस्य विकल्पेन विसर्गः। पक्षे किं भवति? विकल्पेन विसर्गः। विसर्गः न भवति चेत् उत्सर्गसूत्रं प्रवर्तते, विसर्जनीयस्य सह इत्यनेन सकारादेशः भवति। उदाहरणं पश्यामः। हरिः शेते। सो हरिस् शेते ससजुषोरुः खरवसानयोर्विसर्जनीयः। हरिः शेते, अत्र विसर्गस्य शकारे परे विसर्गस्य विसर्ग एव भवति। हरिः शेते इति विसर्गस्यैव उच्चारणं कर्तुं शक्यते। वाशरि इत्यनेन विसर्गस्य विसर्गादेशे कृते हरिः शेते इति रूपम्। विसर्गादेशस्य अभावे विकल्पेन वाशरी इति सूत्रं प्रवर्तते, अतः यदा विसर्गस्य विसर्गः न भवति तदा विसर्जनीयस्य सह इत्यनेन सकारादेशः भवति। हरिस् शेते, तस्य सकारस्य स्तोश्चुनाश्चुः इत्यनेन श्चुत्वं भवति। हरिश्येते इति रूपद्वयम् अत्र सिद्ध्यति। यत्र यत्र विसर्गादनन्तरं श श स भवति तत्र एवं भवति, विसर्गस्य विसर्गः अथवा सकारादेशः, सकारस्य अग्रे श्चुत्वं वा ष्टुत्वं वा भवति। हरिः सुरेशः इत्यत्र सकारे परे हरिः सुरेशः इति वाशरी इत्यनेन विसर्गस्य विसर्गे कृते हरिः सुरेशः इति भवति, अथवा हरिः सुरेशः सकारः विसर्जनीयस्य सह इत्यनेन। शिवशङ्करः, शिवः शङ्करः, शिवशङ्करः, अत्र सकारः सकारस्य श्चुत्वम्। एवं स्कन्दः षण्मुखः, स्कन्दः षण्मुखः, स्कन्दषण्मुखः, अत्र सकारः तस्य ष्टुनाष्टुः इत्यनेन ष्टुत्वम्। एवं च अत्र विसर्जनीयस्य सह इत्यस्य अपवादद्वयं दृष्टं, शर्परे विसर्जनीयः तथा
वा शरी इति तृतीयं तु पूर्वमेव दृष्टमस्ति कुप्वोः कः पौच इति कुप्वोः कः पौ कः पौच विसर्जनीयस्य विसर्जनीयः सूत्रं तु पूर्वं सम्यगेव अधीतम् अस्मिन् प्रसंगे भवति इत्यतः मया पुनः उच्यते there is nothing I mean I have just copy pasted the same slides so there is no difference kavarge pavarge cha visargasya kah paustah chad visargah so anenaiva sutrena ekasmin pakshe jihva muliyah athava upadmaniyah vidhiyate aparasmin pakshe visargasya visargah bhavati iti kupvoh tatra ku pu इत्यनेन कवर्गे पवर्गे परे इत्युक्तं किन्तु इदानीं तु स्पष्टं ज्ञातं स्यात् किमर्थं कवर्गे पवर्गे इत्युक्ते अपि क ख प फ इत्येव यतोहि अन्येषु ग घ ङ ब भ म एतेषु परेषु विसर्गस्य सम्भवः एव नास्ति खरि परे एव विसर्गः विसर्गः अस्ति चेदेव इदं सूत्रम् अतः क ख पफ एतेषु वर्णेषु परेषु जिह्वामूलीयः उपद्मानीयश्च भवति अयमपि विसर्जनीयस्य सः इत्यस्य अपवादः अत्रापि वस्तुतः सकारः प्राप्तः तं बाधित्वा अत्र आदेशः विधीयते उदाहरणमपि तत्रत्यमेव अत्र मया परिवर्तनं न कृतम् विसर्गः पकारे परे उपध्मानीयः भवति अत्र एतावत्तु ज्ञातं कुप्वोः कः पौच इत्यस्य उदाहरणानि तु बहूनि सन्ति अन्तःपुरं कः पठति तरुः फलति कः खनति रामः कः सर्वत्रापि ककारः पकारः अस्ति चेत् जिह्वामूलीयः उपद्मानीयश्च भवति इति अग्रे किं भवति इति चेत् कुप्वोः कः पौच इति सूत्रात् अनन्तरं कः पयोः अपवादः विधीयते तत्र सूत्र क्रमं जानन्ति चेत् तत्र सोपदादौ इणश्रः इत्यस्ति अत्रैव वयं पश्यामः चेत् कुप्वोः कः पौच तत्र विसर्जनीयस्य सः इत्यनेन सकारादेशः कृतः शर्परे विसर्जनीयः वा शरि कुप्वोः कः पौच इति सूत्रत्रयमपि सकारादेशस्य अपवादः एकत्र विसर्गस्य विसर्गः भवति अपरस्मिन् विसर्गस्य विसर्गः विकल्पेन भवति तृतीये तु विसर्गस्य स्थाने जिह्वामूलीय उपद्मानीयौ विसर्गश्च भवतः अग्रे सोपदानौ इणश्रः इत्यारभ्य बहुभिः सूत्रैः कुप्वोः कः पौच इत्यस्य अपवादाः कथ्यन्ते यत्र वस्तुतः जिह्वामूलीयः उपद्मानीयो वा भवेत् तस्य अपवादत्वेन सकारः अथवा षकारः एतैः सूत्रैः दीयते तानि एकं सूत्रं न एतानि सर्वाणि अपि सूत्राणि सो फ्रम् 38 टिल् 54 सो आल्मोस्ट् 20 सो ओके 16 15 टु 16 सूत्रास् दे गिव् ईदर् सकार आर् षकार टु द विसर्ग as apavada to kupvoh kah paucha atra etani sutrani visarga sandhi prakarane na santi asmabhih idanim nadhiyante so we are not going to study any of these sutras because the laghu kaumudi does not touch them at all tathapi tatra apavadah asti iti gnyatavyam etohi bahutra etadrishah shabdah अस्माभिः पठ्यन्ते यशः काम्यति इत्यस्ति तत्र वस्तुतः किं भवेत् विसर्गः अस्ति विसर्गादनन्तरं ककारः अस्ति तर्हि किं भवेत् कुप्वोः कः पौच इत्यनेन
जिह्वामूलीयः भवेत् यशः काम्यति इति किन्तु तत्र रूपमस्ति यशस्काम्यति इति एवमेव सर्पिः काम्यति इत्यत्र सर्पिः काम्यति इति षकारः तत्र कः नियमः विसर्गात् पूर्वम् अकारः अस्ति चेत् तत्र सकारः भवति अन्यः कोऽपि स्वरः इ ऊ ऋ ल इत्यादि यः कोऽपि स्वरः अस्ति चेत् षकारः भवति सोपदादौ इणः शः इण् इत्युक्ते इ ऊ ऋ ल ए ओ ऐ औ इत्यादि अकारं विहाय अन्ये स्वराः सन्ति चेत् षकारः इति नियमः तथैव एतत्तु बहु प्रसिद्धं नमस्कारः कथं नमस्कारः नमः कृ कार इत्यस्ति नमःकारः इत्येव किल भवेत् इति चेत् तत्र सूत्रमपि अस्माभिः मौखिकपारायणे उच्यते नमस्पुरसोर्गत्योः इति तेन सूत्रेण तत्र सकारः जिह्वामूलीयस्य अपवादत्वेन दीयते नमस्कारः नमस्करोति एवं पुरस्कारः पुरस्करोति तिरस्कारः तिरस्करोति एतेषु सर्वेषु अपि जिह्वामूलीयस्य अपवादत्वेन सकारः दीयते वाचस्पतिः बृहस्पतिः इत्यादि शब्दाः तत्रापि वाचस्पतिः इत्यत्र उपध्मानीयः प्राप्तः किन्तु सूत्रमस्ति There are different sutras for each of these. It is not by the same sutra. I am just showing some common examples where there is either sakara or shakara as an apavada to kupvoh kahpaucha. Bhratush putraha. Tatra bhratuhu putraha ityatra visargasya shakara adeshaha vidhiyate. So all these are examples. There is a set of sutras. So if you are interested, you can study in the Siddhanta Kaumudi or you can go through these sutras in ashtadhyayi.com. There is nothing very complicated. It is just a set. So there are specific words for which instead of Jihva Mooliya or Upadmaniya, you will get Sakara or Shakara. They are fairly easy. If you ever come across such a word, You should know where to look for those sutras. Tadarthameva maya idam uchyate. Atra vyakarane dvedha pravrittih. Ekam tu sarvani sutrani jnatva sarvam manasi sthapayamaha iti ekam. Tattu vayyakaranam bhavati. Yetu vyakaranam eva atyantam gadham adhyetum ichyanti tesham krute. सर्वाणि सूत्राणि कंठस्थानि भवेयुः तेषाम् अर्थः मनसि भवेत् उदाहरणानि ज्ञातानि इति किन्तु लघुसिद्धान्तकौमुद्याः अध्ययने तत् लक्ष्यं न भवति लघुसिद्धान्तकौमुदी तु पाणिनीयप्रवेशाय यदा प्रवेशः क्रियते तत्र किञ्चित् रोड् मैप् इव कुत्र किमस्ति इति जानीमः चेत् अस्तु तत्र गत्वा अस्य सूत्रं प्राप्तुं शक्यते इति ज्ञातव्यं तेन उपयोगाय भवति तदर्थमेव उच्यते यत्र एतादृशाः शब्दाः किमर्थं जिह्वामूलीयः नास्ति उपध्मानीयः नास्ति इति भाति तदा अत्र उत्तरं लभ्यते इत्येतावदेव उच्यते सो वी आर् नाट् गोयिङ्ग् इन् टु एनी स्पेसिफिक् सूत्र इन् दिस् सेक्षन् बिकास् इट् इस् औट् आफ् स्कोप् फार् लघुकौमुदी But this is where you will find all those sutras. So, evam cha. So, now if we go back to this initial one. So, we have seen all these, right? Atra sakara deshaha. Visargasya sakara deshe sutram visarjaniyasya saha iti. Jihva mooliya upadmaniyo visargaha. तस्य सूत्रं भवति कुप्वोः कः पौच विसर्गस्य विसर्गः कुत्र भवति शर्परे विसर्जनीयः इत्यनेन नित्यं विसर्गस्य विसर्गः भवति वाशरि इत्यनेन विकल्पेन विसर्गस्य विसर्गः भवति सत्त्वशत्वे तु जिह्वामूलीयस्य उपध्मानीयस्य वा अपवादत्वेन
भिन्नेषु पदेषु भवन्ति. सो वी डोंट गो इनटू फुल डिटेल ऑफ दिस बट वी जस्ट नो दैट इट इज अ पॉसिबिलिटी. दिस होल सेक्शन इज कॉमन टू एनी काइंड ऑफ रेफ whether we are deriving it from ru or it is just a repha. So always if it is followed by khar letter, then it will all follow the same path. Or if it is avasana, we will just have a visarga. Now what is remaining? Tatra varanaha mukhyataha tredha swaraha mruduvyanjanani karkashavyanjanani. अच् हश् खर् इति त्रिविधाः वर्णाः मुख्याः. तत्र खरि परे विसर्गः तस्य आदेशाः भवन्ति. तर्हि अचि परे अथवा हशि परे स्वरे मृदुव्यञ्जने वा किं भवति इति अग्रे वयं जानीमः. तत्रैव उत्तमं यकारलोपः इत्यादि सर्वमपि प्रवर्तते. सो अद्य एतावता अलम् एतानि उदाहरणानि सन्ति. अग्रे तत्र अभ्यासः केचन श्लोकाः अथवा श्लोकस्य भागः दत्तः. तत्र यत्र विसर्गः दत्तः अस्ति तस्य सूत्रं लेखनीयं. यदि सकारः दत्तः तस्य सूत्रं लेखनीयम्. अत्र यथा दत्तमस्ति तथा निष्पादयितुं यत् सूत्रम् अपेक्षते तल्लेखनीयम्. सो देर् आर् डिफरेण्ट् वेस् आफ् रैटिङ्ग् इट्. यु केन् रैट् सम्मितसमः वित् डबल् सकार. दट् इस् नाट् द इण्टेन्शन्. द इण्टेन्शन् हियर् इस् मेन्शन् वाट् इस् द सूत्र विच् गिव्स् द विसर्ग. इफ् देर् इस् सकार मेन्शन् वाट् इस् द सूत्र विच् गिव्स् सकार. द्वितीये गृहकार्ये तु सर्वाणि साधुरूपाणि लिखत संहितायाम्. Assume that there is samhita and tell what are the possible correct forms. All possible correct forms. Okay. Adya etavadeva. Samayah asti ataha prashnaha santi chet prachantu. Gatavarge bahavaha prashnaha asan. Keshanchid uttaram datum na shaktavati. Since bhratuhu is a rakaranta word, can't it be bhratur putra? No, visarga is nitya. Kharavasanayor visarjaniyaha is a nitya sutra. So you have to convert the repha to a visarga. And once you have it, the sattva and shattva, they are also nitya sutras. So you cannot stop somewhere at random. So you have to go forward and do all the possible sutras. Madhye kutrapi sthagayitum na shakyate yatra nitya sutrani santi tatra tesham pravrittih nischayena bhavati. Okay. Udbhavah kshobhano devah satyam tadapi prayah abhyase kutrapi asti tatra api sharpare visarjaniyah ityanena visargasya visargah. How to split chad visargah and what exactly is its meaning? So kupvoh kah paucha iti sutrasya arthe chad visargah iti diyate. So kupvoh kah pau cha ityatra chakara grahanena visargasya visargah ityapi arthah labhyate. If he just said kupvoh kah pau tada kim abhavishyat? केवलं जिह्वामूलीयः अथवा उपध्मानीयः इत्येव अर्थः स्यात्. विसर्गसहितं रूपं न शुद्धं स्यात्. सो द अडिशन् आफ् च एण्ड् जिह्वामूलीय उपध्मानीय एण्ड् वाट् एण्ड् अ विसर्ग आल्सो. ओके. Shivasutah and Shivasutah as a samasa may mean differently. No, if you have a samasa, it would be Shivasutah. You will not get Shivasutah in a samasa because the vibhakti is dropped on the purva pada. If you do a samasa as
शिवस्य सुतः शिवसुतः इत्येव भवति। शिवः सुतः इति पृथक् पदम् अस्ति चेदेव शिवसुतः इति भवति। Can you please explain 8.3.40 namas purasor gatyohu? It's very simple sutra. Wherever namas or puras has a gati samya, then the visarga is replaced by sakara. So when do they have gati samya? Whenever it is followed by kriya yoga. Upasargaha kriya yoga gatishcha iti gati samya vidhiyate. Tatraiva namas sityasya puras sityasya cha. साक्षात् प्रभृतीनि च इत्यनेन गतिसंज्ञा अस्ति। यत्र गतिसंज्ञा अस्ति तत्र नमस् इत्यत्र यः विसर्गः तस्य सकारादेशः भवति इत्यर्थः। वेरेवर् यु सी नमस्करोति और् नमस्कार एट्सेट्रा यु केन् जस्ट् पुट् नमस् पुरस्वर् गत्योः। ईज् 8.3.37 नित्य 8.3.37 इस् दिस् कुप्वोक् आफ् पौच ईज् नित्य यस् Of course, unless it is overruled by an apavada, kupvoh kah paucha is nitya. You have to do either nitya, but it offers two options. The sutra is a nitya sutra, but the same sutra will give you two options. One is an option with jihva muliya and the other is an option with visarga. Ubhayam api anenaiva sutrena diyate, iram sutram nitya sutram eva. सो इदं विहाय तत्र विसर्जनीयस्य सह इत्येतत् प्रति गन्तुं न शक्नुमः। हौ टु रेकग्नैज् वेन् टु डु जिह्वामूलीय उपध्मानीय अण्ड् वेन् टु आड् स अण्ड् ष तदर्थं तानि सूत्राणि पठनीयानि। यदि सर्वं ज्ञातव्यं यत् कुत्र सकारः षकारः भवति इति तर्हि तानि सूत्राणि एव पठनीयानि। तत्र दे आर् वेरि वेरि स्पेसिफिक्, तत्र सामान्यनियमाः इति न, विशिष्य यत्र यत्र तत्र सूत्रमस्ति तत्र रूपं तथा भवति इति। तेषां सूत्राणाम् अध्ययनं विना तद्वक्तुं नैव शक्यते। विच् इस् काल्ड् द विकल्परूपम् इन् वाशरी अण्ड् कुप्वोः कः पौच। सि तत्र वाशरी इत्यत्र विसर्गस्य विसर्गः विधीयते। सो द डिरेक्ट् रिसल्टेण्ट् आफ् द सूत्र ईस् विसर्ग। पक्षे अर्थात् विसर्गस्य अभावे विसर्जनीयस्य सह इत्यनेन सकारादेशः भवति। सो वाशरी इत्यनेन विसर्गः एव भवति, तस्य अभावे विसर्जनीयस्य सह इत्यनेन सकारादेशः भवति। अत्र तथा नास्ति। कुप्वोः कः पौच इत्यत्र एकेनैव सूत्रेण उपध्मानीयः अपि विधीयते, विसर्गः अपि विधीयते, तत्र उभयोः एकमेव सूत्रम्। देर् आर् नो मल्टिपल् सूत्रास् इन् कुप्वोः कः पौच। इट् इस् द सेम् सूत्र विच् गिव्स् बोत् फार्म्स्, वेर् आस् इन् द अदर् केस् वाशरी इत्यनेन विसर्गः भवति, तदभावे विसर्जनीयस्य सह इत्यनेन सकारः भवति। In the second last slide, does the numbering have any meaning? I don't know what is the second last slide. Sorry. what is the second last slide today? I don't know. I think maybe you're referring to this one. So in this slide, numbering does not have any meaning. It is just to the previous case I had listed 8 karyas. So 1, 2, 3, 4, 5, 6, 7, 8. So these 8 correspond to that. That is all. The order or this one does not matter. So purvatra yadyat samanyataha visarga sandhihi iti uktam tasyaiva sankhya atra datta tavadeva. Tatra vishishya sankhyayaha kimapi pramukhyam nasti. धीः इति रेफान्तं वा नास्ति। धीस् शब्दः, धी शब्दः तत्र सकारः, प्रत्ययस्य सकारः। इन् गृहकार्यं टु विल् द सेकेण्ड् वर्ड् हाव् अवसान आफ्टर् इट्?
कैन इट हैव संहितायां यदि इदं न कुत्र अस्ति गृहकार्यं मेरोरिव इत्यत्र वा मेरोरिव गौः अस्ति इत्यत्र निश्चयेन अवसानम् एव स्वीकरणीयं यतोहि अवसानं नास्ति चेत् अत्र विसर्गस्य सम्भवः नास्ति सो गौः अस्ति इत्यत्र संहिता नास्ति इत्येव मन्तव्यम् अन्यत्र सर्वत्र संहिता अस्ति इत्येव यतोहि संहिता नास्ति चेत् मेरोर् इति रेफान्ततया न तिष्ठति खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः भवत्येव सो सेकेण्ड् वर्ड् मेरोरिव इट् ईस् पासिबल् ओन्ली इन् संहिता इट् केनाट् हाव् अवसान ओम शांतिः शांतिः आर शांति शांतिः बोथ आर वैलिड यस शांतिः प्लस शांतिः तत्र वाशरि इत्यनेन विकल्पेन विसर्गस्य विसर्गः नो चेत् सकारः श्चुत्वम् फॉर विसर्जनीयस्य शुड वी स्टार्ट फ्रॉम सकार देन रुत्वम और डायरेक्ट For whichever sutra in the Visarga Sandhi Prakarana, you don't have a choice. You always start from Sakara or from Repha. So if you want to start from Repha, it has to be those specific words. No chet Sakara Deva Arambhaha Karaniyaha. If we see Ramaha Gacchati written, But if we read it as Ramo Gacchati, are we breaking the rules of Visarga Sandhi? See, Tatra Yaha Likhati Tasya Icha Samhita Bhavaha. Yaha Pathati Tasya Icha Yadi Samhita Bhavati Tarhi Patitum Shakyate. So it is what we call Vivaksha. So there is the Vivaksha of the speaker or the writer, and there is the Vivaksha of the listener. Especially we do the reverse many times. Vishishya Shastra Grantheshu Tatra Yal Likhitam Tatru Samhitaya Likhitam Bhavati. Kintu Yada Vayam Pathamaha Tada Avagamanartham Samhitam Bhitva Asmabhihi Pathanam Kriyate. Ta Doshaha Iti Vaktum Nashakyate. Okay. So nobody can fix avasana or samhita. It purely depends on the speaker or the reader. For shankhascha, should we start at shankhas and show all the steps or can we start at shankhaha? Repeat again and again and again. For this course, You should always start at the prarambha rupa of sakara or rutva. If you are teaching a normal class, you can do whatever you want. You can say shankhaha plus cha shankhascha, it is fine. In this course, because we are studying all the steps of visarga sandhi, you have to start either with original sakara and do sasajushoruhu or start with repha, wherever it is there. चाद् विसर्गः च आत् विसर्गः न चात् चात् नाम च इति शब्दस्य पञ्चमी च ग्रहणात् इत्यर्थः सो चाद् विसर्गः इज डायरेक्ट पञ्चमी विभक्ति ऑन द वर्ड च सो बिकॉज ही इज अटरिंग द वर्ड च इत्यर्थः इट इज नॉट च आत् विसर्गः कूपी खन्यते खन्यन्ते और खायन्ते इत्यत्र जिह्वा मूलीयः न भवति वा भवति सो इफ यू हैव कूपी खायन्ते तत्र जिह्वा मूलीयः भवति स्लाइड नंबर 41 और 42 सी इन दिस इट इज संहितायाम इज वेरी क्लियरली मेंशन्ड सो अत्र संहितायाम एव रूपाणि लेखनीयानि संहिता भावे रूपाणि न लेखनीयानि Why is it gauhu asti? Wouldn't it be lopa? There is no lopa in gaurasti. If there is samhita,
गौस् अस्ति ससजुषोरुः इत्यनेन ऋत्वे गौरस्ति इति भवति संहिता नास्ति चेत् तत्र खरवसानयोर् विसर्जनीयः इत्यनेन विसर्गः भवति दैट्स ऑल देयर इज नो पॉसिबिलिटी ऑफ लोप इन गौरस्ति ओके While chanting shlokas, isn't it compulsory to say with sandhi? Usually, yes. Shlokocharana samaye prayena sandhim krutva eva uccharanam kriyate. Tatra anya prashnaha santi kaha balaha kim bhavati ityadi. Tatsarvam agre pathamaha itopi asmabhihi sarve sandhayaha na adhitaha lopaha उत्वम इत्यादि सर्वे अग्रिम वर्गेषु वयं पठिष्यामः अस्तु अग्रिम वर्गे अनुवर्तयिष्यामः येनाक्षर समाम्नायम अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदीम